अथाष्टाविंशत्यधिकशततमः सर्गः। शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठम् रामम् सत्यपराक्रमम्। पूजिता मामिका माता दत्तम् राज्यमिदम् मम तद्ददामि पुनस्तुभ्यम् यथा त्वमददा मम। धुरमेकाकिनान्यस्ताम् वृषभेण बलीयसा किशोरवद्गुरुम् भारम् न वोढुमहमुत्सहे। वारिवेगेन महता भिन्नः सेतुरिव क्षरन् दुर्बन्धनमिदम् मन्ये राज्यच्छिद्रमसंवृतम्। गतिम् खर इवाश्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे वीर तव मार्गमरिन्दम। यथा चारोपितो वृक्षो दातश्चान्तर्निवेशने महानपि दुरारोहो महास्कन्धः प्रशाखवान्। शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थम् यस्य हेतोः सरोपितः। एषोपमा महाबाहो त्वमर्थम् वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वम् भर्ता भृत्यान्न शाधिः। जगदद्याभिषिक्तम् त्वामनुपश्यतु राघव प्रतपन्तमिवादित्यम् मध्याह्ने दीप्ततेजसम्। तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिःस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्वशेष्व च। यावदावर्तते चक्रम् यावती च वसुन्धरा तावत्त्वमिह लोकस्य स्वामित्वमनुवर्तय। भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे। ततः शत्रुघ्नवचनान्निपुणाश्मश्रुवर्धनाः सुखहस्ताः सुशीघ्राश्च राघवम् पर्यवारयन्। पूर्वम् तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे। विशोधितजटस्नातश्चित्रमाल्यानुलेपनः महार्हवसनोपेतस्तस्थौ तत्र श्रियाज्वलन्। प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवानिक्ष्वाकुकुलवर्धनः। प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुर्मनस्विन्यो मनोहरम्। ततो वानरपत्नीनाम् सर्वासामेव शोभनम् चकार यत्रात् कौसल्या प्रहृष्टा पुत्रवत्सला। ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वाभिचक्रामरथम् सर्वाङ्गशोभनम्। अग्न्यर्कामलसङ्काशम् दिव्यम् दृष्ट्वा रथम् स्थितम् आरुरोह महाबाहू रामः परपुरम् जयः। सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युती स्नातौ दिव्यनिभैर्वस्त्रैर्जग्मतुः शुभकुण्डलौ। सर्वाभरणजुष्टाश्च ययुस्ताः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुम् नगरमुत्सुकाः। अयोध्यायाम् च सचिवा राज्ञो दशरथस्य च पुरोहितम् पुरस्कृत्य मन्त्रयामासुरर्थवत्। अशोको विजयश्चैव सिद्धार्थश्च समाहिताः मन्त्रयन् रामवृद्ध्यर्थमृद्ध्यर्थम् नगरस्य च। सर्वमेवाभिषेकार्थम् जयार्हस्य महात्मनः कर्तुमर्हथ रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्य च पुरोहितः। नगरान्निर्ययुस्तूर्णम् रामदर्शनबुद्धयः हरियुक्तम् सहस्राक्षो रथमिन्द्र इवानघः। प्रययौ रथमास्थाय रामो नगरमुत्तमम् जग्राह भरतो रश्मीन् शत्रुघ्नश्छत्रमाददे। लक्ष्मणो व्यजनन्तस्य मूर्ध्नि संवीजयंस्तदा श्वेतम् च बालव्यजनम् जगृहे परितस्थितः। अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः। ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः। ततः शत्रुञ्जयम् नाम कुञ्जरम् पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवगर्षभः। नवनागसहस्राणि ययुरास्थाय वानराः मानुषम् विग्रहम् कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनाम् च निःस्वनैः प्रययौ पुरुषव्याघ्रस्ताम् पुरीम् हर्म्यमालिनीम्। ददृशुस्ते समायान्तम् राघवम् सपुरःसरम् विराजमानम् वपुषा रथेनातिरथम् तदा ते वर्धयित्वा काकुत्स्थम् रामेण प्रतिनन्दिताः। अनुजग्मुर्महात्मानम् भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः। श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः स पुरोगामिभिस्तूर्यैस्तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि वृतो ययौ। अक्षतम् जातरूपम् च गावः कन्याः सह द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः। सख्यम् च रामः सुग्रीवे प्रभावम् चानिलात्मजे वानराणाम् च तत्कर्म ह्याच चक्षेथ मन्त्रिणा। श्रुत्वा च विस्मयम् जग्मुरयोध्यापुरवासिनः वानराणाम् च तत्कर्म राक्षसानाम् च तद्बलम् विभीषणस्य संयोगमाचचक्षेथ मन्त्रिणा। द्युतिमानेतदाख्याय रामो वानरसंयुतः हृष्टपुष्टजनाकीर्णामयोध्याम् प्रविवेशसः। ततो ह्यभ्युच्छ्रयन् पौराः पताकाश्च गृहे गृहे ऐक्ष्वाकाध्युषितम् रम्यमाससादपितुर्गृहम्। अथाब्रवीद्राजपुत्रो भरतम् धर्मिणाम् वरम् अर्थोपहितया वाचा मधुरम् रघुनन्दनः। पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्याम् च सुमित्राम् च कैकेयीमभिवाद्य च। तच्च मद्भवनम् श्रेष्ठम् साशोकवनिकम् महत् मुक्ता वैदूर्यसङ्कीर्णम् सुग्रीवाय निवेदय। तस्य तद्वचनम् श्रुत्वा भरतः सत्यविक्रमः हस्ते गृहीत्वा सुग्रीवम् प्रविवेशतमालयम्। ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रम् शत्रुघ्नेन प्रचोदिताः। उवाच च महातेजाः सुग्रीवम् राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो। सौवर्णान् वानरेन्द्राणाम् चतुर्णाम् चतुरो घटान् ददौ क्षिप्रम् स सुग्रीवः सर्वरत्नविभूषितान्। तथा प्रत्यूष समये चतुर्णाम् सागराम्भसाम् पूर्णैर्घटैः प्रतीक्षध्वम् तथा कुरुत वानराः। एवमुक्ता महात्मानो वानरा वारणोपमाः उत्पेतुर्गगनम् शीघ्रम् गरुडा इव शीघ्रगाः। जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः ऋषभश्चैव कलशान् जलपूर्णानथानयन्। नदीशतानाम् पञ्चानाम् जलम् कुम्भैरुपाहरन् पूर्वात् समुद्रात् कलशम् जलपूर्णमथानयत्। सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् ऋषभो दक्षिणात्तूर्णम् समुद्राज्जलमानयत्। रक्तचन्दनकर्पूरैः संवृतम् काञ्चनम् घटम् गवयः पश्चिमात्तोयमाजहारमहार्णवात्। रत्नकुम्भेन महता शीतम् मारुतविक्रमः उत्तराच्च जलम् शीघ्रम् गरुडानिलविक्रमः। आजहार स धर्मात्मा निलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतम् प्रेक्ष्य तज्जलम्। अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह। पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत्। ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह। रामम् रत्नमये पीठे सह सीतम् न्यवेशयत्। वसिष्ठो वामदेवश्च जाबालिरथ काश्यपः। कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा। अभ्यषिञ्चन्नरव्याघ्रम् प्रसन्नेन सुगन्धिना। सलिलेन सहस्राक्षम् वसवो वासवम् यथा। ऋत्विग्भिर्ब्राह्मणैः पूर्वम् कन्याभिर्मन्त्रिभिस्तथा। योधैश्चैवाभ्यषिञ्चस्ते सम्प्रहृष्टैः सनैगमैः। सर्वौषधिरसैश्चापि दैवतैर्नभसि स्थितैः। चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः। ब्रह्मणा निर्मितम् पूर्वम् किरीटम् रत्नशोभितम्। अभिषिक्तः पुरा येन मनुस्तम् दीप्ततेजसम्। तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः। सभायाम् हेमक्लुप्तायाम् शोभितायाम् महाधनैः। रत्नैर्नानाविधैश्चैव चित्रितायाम् सुशोभनैः। नानारत्नमये पीठे कल्पयित्वा यथाविधि। किरीटेन ततः पश्चाद्वसिष्ठेन महात्मना। ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यत राघवः। छत्रम् तस्य च जग्राह शत्रुघ्नः पाण्डुरम् शुभम्। श्वेतम् च वालव्यजनम् सुग्रीवो वानरेश्वरः। अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः। मालाम् ज्वलन्तीम् वपुषा काञ्चनीम् शतपुष्कराम्। राघवाय ददौ वायुर्वासवेन प्रचोदितः। सर्वरत्नसमायुक्तम् मणिभिश्च विभूषितम्। मुक्ताहारम् नरेन्द्राय ददौ शक्रप्रचोदितः। प्रजगुर्देव गन्धर्वाननृतुश्चाप्सरोगणाः। अभिषेके तदर्हस्य तदा रामस्य धीमतः। भूमिः सस्यवती चैव फलवन्तश्च पादपाः। गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे। सहस्रशतमश्वानाम् धेनूनाम् च गवाम् तथा। ददौ शतवृषान् पूर्वम् द्विजेभ्यो मनुजर्षभः। 30 कोटीर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः। नानाभरणवस्त्राणि महार्हाणि च राघवः। अर्करश्मिप्रतीकाशाम् काञ्चनीम् मणिविग्रहाम्। सुग्रीवाय स्रजम् दिव्याम् प्रायच्छन्मनुजाधिपः। वैदूर्यमयचित्रे च चन्द्ररश्मिविभूषिते। बालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ। मणिप्रवरजुष्टम् तम् मुक्ताहारमनुत्तमम्। सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम्। अरजे वाससी दिव्ये शुभान्याभरणानि च। अवेक्षमाणा वैदेही प्रददौ वायुसूनवे। अवमुच्यात्मनः कण्ठाद्धारम् जनकनन्दिनी। अवैक्षत हरीन् सर्वान् भर्तारम् च मुहुर्मुहुः। तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजा। प्रदेहि सुभगेहारम् यस्य तुष्टासि भामिनी। अथ सा वायुपुत्राय तम् हारमसिते क्षणा। तेजोधृतिर्यशोदाक्ष्यम् सामर्थ्यम् विनयोणयः। पौरुषम् विक्रमो बुद्धिर्यस्मिन्नेतानि नित्यदा। हनूमांस्तेन हारेण शुशुभे वानरर्षभः। चन्द्रांशुचय गौरेण श्वेताभ्रेण यथाचलः। सर्वे वानरवृद्धाश्च ये चान्ये वानरोत्तमाः। वासोभिर्भूषणैश्चैव यथार्हम् प्रतिपूजिताः। विभीषणोऽथ सुग्रीवो हनूमान् जाम्बवांस्तथा। सर्वे वानरमुख्याश्च रामेणाक्लिष्टकर्मणा। यथार्हम् पूजिताः सर्वे कामैरत्नैश्च पुष्कलैः। प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम्। ततो द्विविदमैन्दाभ्याम् नीलाय च परम् तपः। सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः। दृष्ट्वा सर्वे महात्मानस्ततस्ते वानरर्षभाः। विसृष्टाः पार्थिवेन्द्रेण किष्किन्धाम् समुपागमन्। सुग्रीवो वानरः श्रेष्ठो दृष्ट्वा रामाभिषेचनम्। पूजितश्चैव रामेण किष्किन्धान् प्राविशत्पुरीम्। विभीषणोऽपि धर्मात्मा सहतैर्नैरृतर्षभैः। लब्ध्वा कुलधनम् राजा लङ्काम् प्रायान्महायशाः। स राज्यमखिलम् शासन्निहतारिर्महायशाः। राघवः परमोदारः शशास परया मुदा। उवाच लक्ष्मणम् रामो धर्मज्ञम् धर्मवत्सलः। आतिष्ठ धर्मज्ञ मया सहे माम् गाम् पूर्वराजाध्युषिताम् बलेन। तुल्यम् मया त्वम् पितृभिर्धृता याताम् यौवराज्येधुरमुद्वहस्व। सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगम्। नियुज्यमानो भुवि यौवराज्ये ततोऽभ्यषिञ्चद्भरतम् महात्मा। पौण्डरीकाश्वमेधाभ्याम् वाजपेयेन चासकृत्। अन्यैश्च विविधैर्यज्ञैरयजत् पार्थिवात्मजः। राज्यम् 10,000 प्राप्य वर्षाणि राघवः। शताश्वमेधानाजह्रे सदश्वान् भूरि दक्षिणान्। आजानुलम्बि बाहुः स महावक्षाः प्रतापवान्। लक्ष्मणानुचरो रामः शशास पृथिवीमिमाम्। राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम्। ईजे बहुविधैर्यज्ञैः स सुहृज्ञातिबान्धवः। न पर्यदेवन् विधवा न च व्यालकृतम् भयम्। न व्याधिजम् भयम् चासीद्रामे राज्यम् प्रशासति। निर्दस्युरभवल्लोको नानर्थम् कश्चिदस्पृशत्। न च स्ववृद्धा बालानाम् प्रेतकार्याणि कुर्वते। सर्वम् मुदितमेवासीत् सर्वो धर्मपरोऽभवत्। राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम्। आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः। निरामया विशोकाश्च रामे राज्यम् प्रशासति। रामो रामो राम इति प्रजानामभवन् कथाः। रामभूतम् जगदभूद्रामे राज्यम् प्रशासति। नित्यमूला नित्यफलास्तरवस्तत्र पुष्पिताः। कामवर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः। ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः। स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः। आसन् प्रजा धर्मपरा रामे शासति नानृताः। सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः। 10 वर्षसहस्राणि 10 वर्षशतानि च। भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत्। धर्म्यम् यशस्यमायुष्यम् राज्ञाम् च विजयावहम्। आदिकाव्यमिदम् चार्षम् पुरा वाल्मीकिना कृतम्। यः शृणोति सदा लोके नरः पापात् प्रमुच्यते। पुत्रकामश्च पुत्रान् वै धनकामो धनानि च। लभते मनुजो लोके श्रुत्वा रामाभिषेचनम्। महीम् विजयते राजा रिपूंश्चाप्यधितिष्ठति। राघवेण यथा माता सुमित्रा लक्ष्मणेन च। भरतेन च कैकेयी जीवपुत्रास्तथा स्त्रियः। भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः। श्रुत्वा रामायणमिदम् दीर्घमायुश्च विन्दति। रामस्य विजयम् चेमम् सर्वमक्लिष्टकर्मणः। शृणोति य इदम् काव्यम् पुरा वाल्मीकिना कृतम्। श्रद्दधानो जितक्रोधो दुर्गाण्यतितरत्यसौ। समागम्य प्रवासान्ते रमन्ते सह बान्धवैः। शृण्वन्ति य इदम् काव्यम् पुरा वाल्मीकिना कृतम्। ते प्रार्थितान् वरान् सर्वान् प्राप्नुवन्तीह राघवात्। श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम्। विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै। विजयेत महीम् राजा प्रवासी स्वस्तिमान् भवेत्। स्त्रियो रजस्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान्। पूजयंश्च पठंश्चैनमितिहासम् पुरातनम्। सर्वपापैः प्रमुच्येत दीर्घमायुरवाप्नुयात्। प्रणम्य शिरसा नित्यम् श्रोतव्यम् क्षत्रियैर्द्विजात्। ऐश्वर्यम् पुत्रलाभश्च भविष्यति न संशयः। रामायणमिदम् कृत्स्नम् शृण्वतः पठतः सदा। प्रीयते सततम् रामः स हि विष्णुः सनातनः। आदिदेवो महाबाहुर्हरिर्नारायणः प्रभुः। साक्षाद्रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते। एवमेतत्पुरावृत्तमाख्यानम् भद्रमस्तु वः। प्रव्याहरत विस्रब्धम् बलम् विष्णोः प्रवर्धताम्। देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा। रामायणस्य श्रवणे तृप्यन्ति पितरः सदा। भक्त्या रामस्य ये चेमाम् संहितामृषिणा कृताम्। ये लिखन्तीह च नरास्तेषाम् वासस्त्रिविष्टपे। कुटुम्बवृद्धिम् धनधान्यवृद्धिम् स्त्रियश्च मुख्याः सुखमुत्तमम् च। श्रुत्वा शुभम् काव्यमिदम् महार्थम् प्राप्नोति सर्वाम् भुवि चार्थसिद्धिम्। आयुष्यमारोग्यकरम् यशस्यम् सौभ्रातृकम् बुद्धिकरम् शुभम् च। श्रोतव्यमेतन्नियमेन सद्भिराख्यानमोजस्करमृद्धिकामैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 28 सर्गः। युद्धकाण्डम् सम्पूर्णम्।